श्रीमन्नारायणीयं दशकं 27 श्रीराब्धिमतनं कूर्मावतारः च दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्तेस्त्वदितरदेवतांशजानाम् शापेन प्रतितजरेत निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु शर्वाद्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभवसमं भवन्तमापुः ब्रह्माद्यैस्तुतमहिमा चिरं तदानीं प्रादुष्यन् वरदपुरपरेण दाम्ना हे देवादितिजकुलैर्विदाय सन्धिं पीयूषं परिमततेति पर्यशास्त्वम् सन्धानं कृतवति दानवैसुरौघे मन्थानं नयति मदेन मन्दराद्रिं भ्रष्टेऽस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वं विनिहितवान् पयःपयोदौ आधाय द्रुतमतवासुकिं वरत्रां पाथोदौ विनिहित सर्वबीजजाले प्रारब्धे मथनविधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करोऽसुरारीन् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीं दुग्धाब्धौ गुरुतरभारतो निमग्ने देवेषु व्यतिततमेषु तत्प्रियैषीः प्राणैः श्रीकमठतनुं कठोरपृष्ठाम् वज्राति स्थिरतरकर्परेण विष्णो विस्तारात् परिगतलक्षयोजनेन अम्भोदे कुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेत उन्मग्ने जटिति तदा धराधरेन्द्रे निर्मेतोर्दृढमिह सम्मदेन सर्वे आविश्य द्वितयगणेऽपि सर्पराजे वैवश्यं परिशमयन्न विवृधस्तान् उद्धाम भ्रमणजवोन्नमत्किरीन्द्र न्यस्तैकस्थिरतरहस्तपङ्कजं त्वाम् अभ्रान्ते विधिगिरिशादय प्रमोदात् उद्भ्रान्तानुनुवुरुपात पुष्पवर्षाः दैत्यौगे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्या तव किल देव वारिवाहाः प्रावर्ष्यन्नमरगणान्न दैत्यसङ्घान् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमतितेऽपि निर्विकारे एकस्त्वं करयुगकृष्टसर्पराजः सम्राजन् पवनपुरेश पाहि रोगात् नारायणाखिलगुरो भगवान् नमस्ते।